हरि ओं सर्वेभ्यो नमः। भाषाध्ययनम्। भाषायाः अध्ययनं कथं क्रियते? भाषाध्ययनं नाम किम्? भाषायाः तेषां मूलभूततत्त्वानाम् अध्ययनं यैः कस्यचित् भाषाविशेषस्य निर्माणम् अभवत्। तादृशानां मूलभूततत्त्वानाम् अध्ययनं क्रियते। भाषाविशेषस्य निर्माणभूतानि तत्त्वानि यानि भवन्ति। अत्र भाषायाः अर्जनं न अपितु भाषायाः समग्रं विवेचनं भवति। भाषाध्ययनस्य तात्पर्यं भाषा अधिगमः नास्ति, अपितु कस्याश्चित् विशिष्टायाः भाषायाः समग्रं विवेचनं विश्लेषणं क्रियते। सस्युर्मते भाषाध्ययनस्य धाराद्वयम् अस्ति। एककालिकी अथवा स्थित्यात्मिका धारा, द्वितीया अस्ति ऐतिहासिकी धारा अथवा गत्यात्मिका धारा। एककालिक्यां तु कस्याचित् भाषायाः तात्कालिकदशायाः अध्ययनं क्रियते। ऐतिहासिकधारायां एकस्याः भाषायाः विविधेषु कालक्रमेषु जायमानानां परिवर्तनानाम् अध्ययनं क्रियते। सस्युर्महोदयस्य उदाहरणं चतुरङ्गक्रीडा वर्तते। चतुरङ्गक्रीडा उवत् भवति भाषाध्ययनम्। यथा वस्तुतः एतानि काष्ठक्रीडनकानि भवन्ति, परन्तु चतुरङ्गक्रीडाव्यवस्थायाम् एतेषां क्रीडनकानां किञ्चन विशिष्टं मूल्यं भवति। अतः भाषायां ध्वनयः यदि क्रमपूर्वकाः भवन्ति चेत् तेषां ध्वनीनां किञ्चन विशिष्टं मूल्यं भवति। वर्णनात्मकाध्ययनस्य समर्थकः अस्ति सस्युर्महोदयः। डॉक्टर ओ.पी. भारद्वाज मते भाषाध्ययनस्य धाराद्वयमस्ति, क्षैतिजाध्ययनधारा, ऊर्ध्वाधर अध्ययनधारा च। स्पष्टमस्ति एतत् सर्वं। क्षैतिजाध्ययनधारायाम् एकस्याः भाषायाः एकस्मिन् काले उपस्थितायाः दशायाः अध्ययनं क्रियते। एकस्मिन् कालखण्डविशेषे क्रियमाणं भाषाध्ययनं क्षैतिजाध्ययनधारायाम् अन्तर्भवति। यथा गुप्तकाले संस्कृतस्य अध्ययनं क्रियते चेत् केवलं गुप्तकालिकसंस्कृतस्य शब्दावल्याः अध्ययनम् अत्र सम्मिलितं भवति। ऊर्ध्वाधराध्ययनधारायां तु ऐतिहासिकम् अध्ययनं भवति। संस्कृतस्य वैदिककालादारभ्य अधुना पर्यन्तं यत् अध्ययनं क्रियते तत् अध्ययनम् ऊर्ध्वाधराध्ययनधारायाम् अन्तर्भवति। क्षैतिजाध्ययनम् एककालिकम् अध्ययनमपि उच्यते। भाषायाः केवलं तात्कालिकदशायाः अध्ययनं भवति अत्र, यथा गुप्तकालिकस्य संस्कृतस्य अध्ययनम्। ऐतिहासिकम् अध्ययनं किम्? अत्र भाषायाः विकासयात्रायाः अध्ययनं क्रियते। विकासस्य कस्याम् अवस्थायां कस्यांश्चित् भाषायां कानि परिवर्तनानि जातानि रूपसन्दर्भे तथा अर्थसन्दर्भे, एतत् सर्वम् उदाहरणम् अत्र सम्मिलितं भवति। यथा संस्कृतस्य विविधासु विकासावस्थासु आद्योपान्तम् अध्ययनम्। तुलनात्मकम् अध्ययनमपि भाषाध्ययनस्य एकः प्रविधिः अस्ति। तुलनात्मके अध्ययने द्वयोः अथवा अनेकासां भाषाणां तत्त्वानां तुलना क्रियते। 67-उत्तर-17-शततमे क्रैस्ताब्दे फ्रांसदेशीयेन धर्मगुरुणा कोर्डो
आख्येन महोदयेन संस्कृतलैटिनयोः तुलनात्मकम् अध्ययनं विहितम्। आरम्भे 84,17तमे क्रैस्ताब्दे जनवरी मासे द एशियाटिक् सोसैटी इत्यस्याः संस्थायाः स्थापना कृता सर् मोनियर् विलियम्स् जोन्स् महोदयेन। तेनोक्तं भाषिकसंरचनायाः दृष्टौ संस्कृतं ग्रीक् तथा लैटिन् भाषाः सजातीयाः वर्तन्ते। तेन महोदयेन संस्कृतस्य महत्त्वं प्रतिपादितं वर्तते। षडशीत्युत्तरसप्तदशशततमे क्रैस्ताब्दे मोनियर् विलियम् जोन्स् महोदयः वदति, यूरोपस्य भारतस्य तथा एशिया क्षेत्रस्य अधिकांशभाषाणां मूलं स्रोतं समानं विद्यते। सा काचित् मूलभाषा वर्तते। षोडशोत्तर अष्टादशशततमे क्रैस्ताब्दे फ्रेंच बाप् नामकः जर्मन् भाषावैज्ञानिकः संस्कृतस्य क्रियारूपाणां व्यवस्थाविषयकं पुस्तकं प्रकाशयति। तत्र तेन संस्कृतं पर्शियन्, ग्रीक्, लैटिन् तथा जर्मन् भाषायाः उद्भवं ज्ञातुं मार्गः प्रशस्तः। तुलनात्मकाध्ययने एतादृशम् अध्ययनम् अन्तर्भवति। त्रयस्त्रिंशदुत्तर अष्टादशशततमवर्षात् 25,000 अष्टादशशततमवर्षपर्यन्तं फ्रेंच बाप् महोदयस्य कालः वर्तते। सः विभिन्नभाषाणां शब्दगतरचनायाः आधारेण आदिमभाषायाः अस्तित्वस्य मतं पुष्टीचकार। 11,000 अष्टादशशततमात् वर्षात् 14,000 अष्टादशशततमवर्षं यावत् रैज्मस् रैस्क् डेनिश् भाषी अयं विद्वान् आसीत्। सः उक्तवान्, भाषायाः अध्ययने शब्दावलीतः अधिकं महत्त्वं स्वनिमस्य अर्थात् ध्वनेः तथा व्याकरणस्य वर्तते। अतः केवलं शब्दावलीनाम् अध्ययनं, शब्दावलीनां समानता भाषयोर्मध्ये तथा महत्त्वपूर्णा न वर्तते। 18,000 अष्टादशशततमवर्षात् 37 अष्टादशशततमवर्षपर्यन्तं जैकब् ग्रिम् नामकः प्रसिद्धः जर्मन् भाषी विद्वान् अभवत्। ग्रिम् नियमः तस्यैव महोदयस्य प्रसिद्धः वर्तते। तेन किं कृतं, चतुर्भागात्मकः एकः ग्रन्थः जर्मन् व्याकरणस्य ग्रन्थः प्रकाशितः। विभिन्नयुगेषु भाषायां स्वनिमपरिवर्तनस्य नियमिता प्रक्रिया भवति इति महोदयः वदति। महोदयस्य सिद्धान्तः अस्ति, विभिन्नयुगेषु भाषायां स्वनिमपरिवर्तनस्य नियमिता प्रक्रिया भवति। स्वनिमपरिवर्तनस्य नियमानां प्रतिपादनं महोदयेन कृतं वर्तते। एते स्वनिमपरिवर्तननियमाः ग्रिमनियमरूपेण प्रसिद्धाः वर्तन्ते। 70 अष्टादशशततमे क्रैस्ताब्दे अस्कोली महोदयः तेन भारत-यूरोपीयपरिवारस्य भाषाः वर्गद्वये विभक्ताः। केन्तुं वर्गः, शतं वर्गः। वस्तुतः शतम् इति संख्यावाचकस्य शब्दस्य कृते लैटिन् भाषायां केन्तुम् इति पर्यायवाचिपदमस्ति, अवेस्ताभाषायां शतम् इति पर्यायवाचिपदम् अस्ति। अर्थः तु शतम् इति संख्या। व्यतिरेकी अध्ययनम्। द्वयोः भाषयोः साम्यवैषम्यतुलना अस्मिन् अध्ययने क्रियते। कुत्र साम्यं? व्यवस्थास्तरे अपि साम्यं वैषम्यं, पुनः संरचनास्तरे साम्यं वैषम्यं। वर्णनात्मकं विवरणात्मकं वा अध्ययनं। वस्तुतः एतत् अध्ययनं त्रिधा भवितुं शक्यमस्ति। एककालिकम्, ऐतिहासिकं, तुलनात्मकम्। अर्थात्
एककालिकं वर्णनात्मकं यत्र व्यवस्थायाः विश्लेषणं वर्णनं वा एकस्मिन् कालखण्डे उपयुज्यमानभाषायाः कृते क्रियते। पुनः एकस्याः भाषायाः आदिमावस्थातः अधुना पर्यन्तं व्यवस्थागत भेदपरिवर्तनं परिलक्ष्य यद् अध्ययनं क्रियते तदपि वर्णनात्मकम् अस्ति। पुनः द्वयोः भाषयोः व्यवस्थाविषयकं तौलनिकम् अध्ययनमपि वर्णनात्मकम् अध्ययनं भवति। सप्तशतम् ईस्वीयपूर्वं भारते पाणिनिः कश्चन महर्षिः बभूव। सः अष्टाध्यायीग्रन्थस्य लेखकः, पाणिनीयव्याकरणस्य निर्माता वर्तते। स एव अस्य सिद्धान्तस्य प्रवर्तकः मन्यते। पुनः द्वितीयः फर्दिनान्द द सस्युर्। सस्युर् महोदयस्य पूर्णं नाम वर्तते फर्दिनान्द द सस्युर्। जेनेवायाम् अस्य जन्म बभूव। कालः वर्तते 750–1800। अयमेव महोदयः आधुनिकभाषाविज्ञानस्य जनकः उच्यते। अस्य महोदयस्य विद्यावारिधिः संस्कृतभाषायां सम्बन्धकारकस्य प्रकृतिः प्रयोगश्च इति शीर्षके वर्तते। अस्य शोधप्रबन्धः संस्कृतभाषायां सम्बन्धकारकविषये वर्तते। सस्युर्महोदयः वर्णनात्मकाध्ययनं समर्थयति। 850–1800 द्विचत्वारिंशदुत्तर-90 यावत् बोआस् नामकः कश्चन अमेरिकी भाषाविद् बभूव। तेन हैण्ड्बुक् आफ् अमेरिकन् इण्डियन् लैङ्ग्वेजेस् इति ग्रन्थस्य रचना कृता। अस्मिन् ग्रन्थे अमेरिका देशस्य मूलनिवासिनां भाषायाः वर्णनात्मकम् अध्ययनं विहितं वर्तते। अनेन महोदयेनैव अमेरिकी वर्णनात्मकभाषाविज्ञानसम्प्रदायस्य प्रवर्तनं कृतम्। अनेन महोदयेन विश्लेषणयुक्तीनाम् आविष्कारः कृतः। कथं काभिः युक्तिभिः कस्याश्चित् भाषायाः अध्ययनं कर्तव्यम् अस्ति। अस्यैव वर्णनात्मकाध्ययनस्य अग्रेसारणं बोआस् महोदयस्य शिष्यः अकरोत्। तस्य नाम वर्तते सपीर्। अतः वर्णनात्मकाध्ययने बोआस् सपीरयोः उल्लेखनीयं योगदानं वर्तते। अस्मिन् अध्ययने आकृतिरूपेण सह व्याकरणस्य अवगमने बलं दीयते। व्यवस्था अध्ययने बलं दीयते। अन्यभाषायाः नियमानाम् अनुप्रयोगः न क्रियते। या विवेच्या भाषा अस्ति तस्याः अध्ययनाय अन्यपारम्परिकव्याकरणस्य अनुप्रयोगः न क्रियते। विवेच्यभाषाया एव विशिष्टव्यवस्थायाः तथा संरचनायाः नियमानाम् अध्ययनं क्रियते। संस्कृतस्य संरचनायां सप्तकारकाणि भवन्ति यथा, परन्तु हिन्द्यां द्वे कारके भवतः अविकारिकारकं विकारिकारकम्। संस्कृतस्य लिङ्गव्यवस्था त्रेधा भवति, परन्तु हिन्द्यां द्वेधा भवति। अत एव अस्मिन् वर्णनात्मके अध्ययने एवम् उक्तं वर्तते यत् विवेच्यभाषायाः विशिष्टा प्रकृतिः भवति, विशिष्टा व्यवस्था भवति। अतः अन्यपारम्परिक व्याकरणस्य अत्र प्रयोगः न कर्तव्यः, अपि तु भाषाविशेषस्य पृथक् अध्ययनं विधेयमस्ति। संरचनात्मकम् अध्ययनं। सामान्यतया पर्यायौ स्तः व्यवस्था संरचना।
वर्णात्मके अध्ययनेऽपि व्यवस्थायाः महत्त्वं वर्तते, व्यवस्थायाः अध्ययनं भवति। पुनः अत्र संरचनात्मकम् अध्ययनं कश्चन सूक्ष्मभेदः वर्तते एव। व्यवस्था का रूपतालिकात्मिका व्यवस्था भवति। यथा वयं विभक्तिः पश्यामः, भवति, गच्छति, पठति, अत्र ति इति समानं रूपम् आगच्छति। अथवा वाक्ये ध्वनिसमुदायस्य रूपं दृष्ट्वा, शब्दस्य रूपं दृष्ट्वा यदध्ययनं क्रियते तद् अध्ययनं व्यवस्थागतं भवति। पुनः विन्यासक्रमात्मिका भवति संरचना। संरचना व्यवस्थयोर्मध्ये अयमेव भेदः। व्यवस्था रूपतालिकात्मिका भवति, संरचना विन्यासक्रमात्मिका भवति। विन्यासो नाम कः? यथा एकस्मिन् वाक्ये कः ध्वनिसमुदायः, कः स्वनिकसमुदायः पूर्वम् आगच्छेत्, कः परम् आगच्छेत्। यथा पूर्वं कर्ता तथा अन्यकारकाणि अन्ते क्रिया इत्यादिकं संरचनागतं भवति। अस्य संरचनात्मकाध्ययनस्यापि प्रवर्तनं भारते एव अभवत्। 700 ईस्वीय पूर्वं भारते संरचनात्मकाध्ययनस्य प्रवर्तकः महर्षि पाणिनिः बभूव। पुनः अस्य महत्त्वं फर्दिनान्द द सस्युर् प्रतिपादितवान्। पूर्वं वर्णात्मकाध्ययनस्य महत्त्वं प्रतिपादितवान्। अनन्तरं तस्यापि सिद्धान्ते विकासः जातः। सः अनन्तरकाले संरचनात्मकम् अध्ययनं महत्त्वपूर्णम् उक्तवान्। ब्लूमफील्ड महोदयेन अस्याध्ययनस्य सूत्रपातः अमेरिकायां कृतः वर्तते। अमेरिकादेशे भाषायाः अध्ययनं संरचनात्मकम् अध्ययनं कृतवान्, संरचनात्मकेन विधिना कृतवान्। ब्लूमफील्ड महोदयः प्रसिद्धः भाषाविद् वर्तते। अस्याध्ययनस्य विकासं कृतवन्तः ब्लाक्, ट्रेगर, हाकेट् महोदयाः। तथा सिद्धान्तस्य पराकाष्ठा दृश्यते जेलिग हैरिस् तथा नॉम चामस्की एतयोः सिद्धान्तेषु। संरचनात्मकम् अध्ययनम् अस्माभिः पठितमस्ति। प्रकार्यात्मकम् अध्ययनम् वस्तुतः अस्मिन् समये एतदेव अध्ययनं भाषायाः क्रियते। संरचनात्मके अध्ययने अर्थमुपरि अवधानं न क्रियते स्म, परन्तु प्रकार्यात्मके अध्ययने सान्दर्भिकार्थस्य महत्त्वं वर्तते। एतदध्ययनं वदति शब्दस्य कोशगत अर्थः तथा महत्त्वपूर्णो न भवति यथा आशयगतः अर्थः अथवा तात्पर्यार्थः। अस्माकम् अभिनवगुप्तसदृशाः आचार्याः तु पूर्वमेव तात्पर्यवृत्तिं मुख्यतया प्रतिपादितवन्तः। सैन्धवमानय इत्यादि प्रयोगाः प्रसिद्धाः एव। ततः पूर्वमपि भारते पाणिनिना प्रकार्यात्मकम् अध्ययनमपि अष्टाध्यायीसन्दर्भे कृतमेव वर्तते। उदाहरणं पश्यामः, प्रमाणं पश्यामः। अतः प्रकार्यात्मकाध्ययनस्य प्रवर्तकः अपि महर्षि पाणिनिः एव वर्तते। ततः परं विकासं कृतवान् अभिनवगुप्तः भारते। उदाहरणं दत्तं दास्यासंयच्छते कामुकः। अत्र सन्दर्भभेदेन विभक्तिभेदः भवति, अतः सन्दर्भस्य महत्त्वं वर्तते। भाषा अध्ययनाय विविधाः पाठशालाः अपि विश्वे संस्थापिताः आसन्। तत्र 1919 वर्षे विलेम् मथेस्यूस् महोदयेन प्राग् पाठशालायाः स्थापना कृता। अस्याः पाठशालायाः ये भाषाविदः आसन् ते आशयस्य अर्थात् सन्दर्भस्य महत्त्वं प्रतिपादितवन्तः। हैलिडे महोदयस्य सम्प्रदायः तु सर्वप्रसिद्धः। अधुना तस्यैव सम्प्रदायस्य
मतम् अनुमतमस्ति, मतं मन्यते। व्यवस्थागतं प्रकार्यात्मकम् अध्ययनम् इति हालिडे महोदयस्य प्रसिद्धानन्तरं विशिष्य पठिष्यामः। प्रकार्यात्मकाध्ययनस्य विकासे निकोलाई सेर्गेयेविच ट्रुबेत्स्काय, आन्द्रे मार्टिने तथा रोमन याकोब्सन प्रभृतयः आसन्। प्रकार्यात्मकाध्ययनस्य लण्डन पाठशाला, प्राग पाठशालायाः विदुषां मतचर्चा कृता एव। अधुना लण्डन पाठशाला जनाः किं वदन्ति पश्यामः। अत्र प्रोफेसर् फर्थ महोदयः विशिष्टः विद्वान् आसीत्। तस्य अनुसारं भाषाध्ययनस्य 4 स्तराः भवन्ति। ध्वन्यात्मकः स्तरः, स्वनिमिकः स्तरः, व्याकरणिकः स्तरः, सान्दर्भिकः अथवा अर्थविषयकः स्तरः। महोदयेन इतोपि विशिष्य प्रकार्यात्मकम् अध्ययनं स्तरदृष्ट्या कृतं वर्तते। हालिडे महोदयस्य व्यवस्थागतं प्रकार्यात्मकम् अस्माभिः पूर्वमुक्तमासीत्। प्रकार्यात्मके अध्ययने हालिडे महोदयस्य एव मतम् अधुना प्रचलितमस्ति। अध्ययनस्य मूलः एककः पाठः अथवा प्रोक्तिः वर्तते। आङ्ग्लभाषायां रजिस्टर् इति उच्यते। सम्पूर्णा एका व्यवस्था शाब्दबोधे कारणं भवति। पृथक् पृथक् अङ्गानि शाब्दबोधे कारणं न भवन्ति। एतदेव मतं वैयाकरणानां वर्तते। वाक्यस्फोटः, अन्ये सर्वेपि स्फोटाः काल्पनिकाः वर्तन्ते। वाक्यं नाम किं? निराकाङ्क्ष बोध प्रतिपादकः सार्थकध्वनिसमुदायः वाक्यम् इति वक्तुं शक्नुमः। धन्यवादाः। जयतु संस्कृतम्।